தொடர்ந்து திரு மாதவ் அவர்களின் அழகான குரலில் சூரிய நமஸ்காரத்தின் 8ஆம் அணுவாக்கத்தில் 5 முதல் 8 வரை உள்ள பகுதிக்கான வேத பாராயணத்தை கேட்டு ரசிப்போம். आरण्यकं முதல் प्रश्नं 8வது अनुवाकम् अनाभोगाः परं मृत्युं पापाः संयन्ति सर्वदा आभोगास्त्वेव संयन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति चतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः त्वन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वेत्था सतो गृहान् कश्यपादुदिताः सूर्याः पापान् निर्घ्नन्ति सर्वदा रोदस्योरन्तर्देशेषु तत्र न्यस्यन्ते वासवैः ते शरीराः प्रपद्यन्ते यथा पुण्यस्य कर्मणः अपाहान्यपादकेशासः तत्र ते योनिजा जनाः मृत्वा पुनर्मृत्युमापद्यन्ते अद्यमाना स्वकर्मभिः आसातिकाह्रमयैव ततः पूयन्ते वासवैः अपैतं मृत्युञ्जयति य एवं वेद स खल्वैवं विद्ब्राह्मणः दीर्घश्रुतमो भवति कश्यपस्यातिथि सिद्धागमनः तस्यैषा भवति आयस्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुहः ऋषिर्ह दीर्घश्रुतमः इन्द्रजघर्मो अतिथिरिति कश्यपः पश्यको भवति यत्सर्वं परिपश्यतीति सौक्ष्म्यात् अथाग्नेरष्टपुरुषस्य तस्यैषा भवति आग्नेनय सुपथा राये अस्मान्।